महिमिन्नः पन्थानं मदनपरिपन्थिप्रणयिनि प्रभुर्निर्नेतुं ते भवति यतमानोऽपि कतमः तथापि श्रीकाञ्चीब्रहृतिरसिके कोऽपि मनसो विपाकस्तत्पादस्तुतिविदिषु जल्पाकयति मां गलग्राही पौरन्धरपुरवनी पल्लवरुचाम् धृतपादाम् ज्ञानाम् अरुणमहासामादिमगुरुः समिन्धे बन्दूकस्तबकसहयुत्वा दिशि दिशि प्रसर्पन् कामाक्षचरणकिरणाम् अरुणिमा मरालीनां यानाभ्यसनकलनामूलगुरवे दरिद्राणां त्राणव्यतिकरसुरोध्यानतरवे ममष्काण्डा प्रौढिप्रकटनतिरस्कारपटवे जनोऽयं कामाक्षः चरणनलिनिया स्पृहयते वहन्ति सैन्दूरीं सरणिमवनम् आम्रपुरी पुरन्ध्री सीमन्ते कविकमलबालार्कसुषमा त्रयी सीमन्तिन्यः स्तनतटनिचोलारुणपटी विभान्ति कामाक्षः पदनलिनकान्तिर्विजयते प्रणम्रीभूतस्य प्रणयकलहत्रस्तमनसः स्मरारातेश्चूडा वितिगृहमेदी हिमकरः ययोः सान्ध्यां कान्तिं वहन्ति सुषमाभि तमोर्मे कामाक्षदयमपतन्द्रं विहरताम् ययोः पीठायन्ते विभुधमुकुटीनां पटलिका ययोः साधायन्ते स्वयं दयाभाजो भणितयः ययोः दासायन्ते सरचितभवाध्याच्चरणयोः तमोर्मे कामाक्ष दिनमनुवरिवर्तु हृदयं नयन्ति सङ्कोचं सरसिजरुचं दिक्परिसरे सृजन्ति लौहित्यं नखकिरणचन्द्रार्थखचिता कवीन्द्राणां कृत्कैरवविकसनोद्योगजननी स्फुरन्ती कामाख्यः चरणरुचिसन्ध्या विजयते ैर्मञ्जीरैः किमपि कथयन्तीव मधुरं पुरस्तादानम्रे पुरविजयिनी स्मेरवदने वयस्येव प्रौढा शिथिलयति या प्रेमकलहप्ररोहं कामाक्षः चरणयुगली सा विजयते सुपर्वस्त्रीलोलालकपरिचितम् षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणिज्योतिररुणैः मृतं काच्यं भोभिः विश्रुमरमरन्दैः सरसिजैः विदत्ते कामाक्षः चरणयुगलं बन्धुपदवीं रजसंसर्गेऽपि स्थितमरजसामेव हृदये परं रक्तत्वेन सितमपि विरक्तैकशरणम् अलभ्यं मन्दानां दददमपि सदा विदत्ते विधत्ते कामाक्षः चरणयुगमाश्चर्यलहरीम् जटला मञ्जीरस्फुरधरणरत्नांशुनिकरैः निषिदन्ति मज्जेन करुचिछूरी गङ्गापयसाम् जगत्राणां कर्तुं जननि मम कामाक्षी नियतं तपश्चर्यां दच्छे तव चरणपाधो जयुगली तुलाकोटि भीति वचसोह। विनम्रं कामाक्षी विसृमरमः पाटलितयोः क्षणं विन्यासेन कपिततमः सोर्मे ललितयोः पुनीयान्मूर्धानां पुरहरपुरन्द्री चरणयोः भवानी दृह्येतां भवनिभीडितेभ्यो मम मुमुस्तमो व्यामोहेभ्यस्तव जननी कामाक्षी चरणौ ययोर्लाक्षाबिन्दुस्फुरणधरणार्ध्वर जटि जटा कुटीरा शोणाङ्कं वहति वपुरेणाङ्ककलिका पवित्रा कुरुयुर्नुः पदतलभुवः पाटलरुचः परागास्ते पापप्रशमनधुरीणाः परशिवे कणं लुब्धम् एशाम् निजशिरसिकामाक्षि विवसा बलन्तो व्यातन्वन्त्यहमहमिहि कां माधवमुखाः बलाकामालाविर्नखरुचिमयीभिः परिवृते विनम्र स्वरनारी कालाम्बुदकुले स्फुरन्तः कामाक्षी स्फुटदलितबन्धूकसुहृदयस्थटिल्लेखायन्ते तव चरणपादोजकिरणाः सरागः स्वदेशः प्रसुर्मरसरोजे प्रतिदिनं निसर्गादाग्रामान्विभुधनमूर्धानमधिकं कथं कारं मातः कथयपदपद्मस्तव सतां नतानां कामाक्षी प्रकटयति कैवल्यसरणिम् जपालक्ष्मीशोणो जनितपरमज्ञाननलिनीविकासव्यासाङ्गो विफलितजगज्जाड्जगरिमा मनःकामाक्षी पूर्वान्द्रिं मे तिलकयतु कामाक्षी तरसा तमष्काण्डद्रोहि तव रमणः नमस्कुर्मः प्रेङ् खन्मणिकटकनीलोत्पलमहः पयोदौ रिङ्खत्पिर्नखकिरणफेनैर्तवलिके स्फुटं कुर्वाणाय प्रबलचलदौर्वनलशिखाविपत्करं कामाक्षः सततमरुनिम्ने चरणयोः शिवेपासायोतामलघनितमः कोपकुभिरे दिना दिशायेतां मम हृदयपादोजविपिने नभोमासायेतां सरसकवितारीतिसरिति त्वदीयो कामाक्षि प्रसृतकिरणौ देवी चरणौ निशक्तं श्रुत्यन्ते नयनमिव सत्पुरुत्तरुचिरैः समैर्जुष्टं शुद्धधैरधरमिव रम्यैर्द्विजगणैः शिवे वक्षो जन्म द्वितीयमिव मुक्ताश्रितमुमे त्वदीयं कामाक्षी प्रणतशरणौ नौमि चरणम् न परिपन्धी प्रणयिनी, प्रणयिने निसर्गप्रेङ्कोलत्कुरलकुलकाला हि शबले न ते विद्रुमरुचां प्रचारं कामाक्षि प्रचुरयति पादाब् च शुष्मा कदा दूरीकर्तुं कटुधुरितकाकोलजनितम् महान्तं सन्तापं मदनपरिभन्ति प्रियतमे क्षणात्ते कामाक्षि त्रिभुवनं परितापहरणे पटीयांसं लप्स्येयपदकमलसेवामृतरसं ययो सान्ध्यं रोचिः सततमर्निम्ने सृहयते ययोच्छान्द्रीकान्तिः परिपतति दृष्ट्वा नखरुचिम् खरुचिं ययोः पाकोऽद्रे कम् भक्त्या किसलयं मदिम्नः कामाक्षा मनसि चरणौ तौ तनुमहे जगन्नेदं दम नेदं परिमिति परित्यर्जयतिभिः कुशाग्रीयस्वान्तैः कुशलदीषणैः शास्त्रशरणौ गवेक्षं कामाक्षी ध्रुवमकृतकानां गिरिसुते हिरामयिदम्पत्यं तव चरणपद्मं विजयते कृतस्नानं शस्त्रामृतसरसि कामाक्षी नितरां दधानं वैसत्यं कलितरसमानन्दसुधया अलङ्कारं भूमेर्मुनिजनमनच्छिन्मय महापयोधैरन्तस्तं तव चरणरत्नं मृगयते मनोगेः मोहोद्भवति मिरपूर्णे मम मुहुः दरिद्राणि कुर्वं दिनकरसहस्राणि किरणैः विदत्तां कामाक्षि प्रसृमर तमोवञ्चनचणः क्षणार्थं सान्निध्यं चरणमणिदीपो जननि ते कवीनां चेतोवन्नखररुचिसम्पर्के विभुधस्रवन्ती स्रोतोवत्पटुमुखरितं हंसकरवैः दिनारम्भा श्रीवन्नियतमरुणच्छायसभगं मदन्तः कामाक्षः स्फुरन्तु पदपङ्केरुहयुगलम् सदा किं तटे किमुकुटैः अधिकमनुना अधिकमणुना योगिमनसा विभन्ते सम्मोहं शिशिरयति भक्तानपिदृशाम् अदृश्यं कामाक्षि प्रकटयति ते पादयुगलम् पवित्राभ्यां वा प्रकृतिमृदुलाभ्यां तवसिवे पदाभ्यां कामाक्षी प्रसभमभिभूतैः सचकितैः प्रवालैरम्भोजैरपि च वनवासा व्रतदशाः सदैवारभ्यन्ते परिचरितनाद्विजगणैः हंसैः कथमपि सदाहंसुलभं निरस्यन्ति जाड्यं नियतजडमध्यैकशरणम् अदोषा सततमपि दोषाप्तिमलिनं पयोजं कामाक्षः परिहसति पादाब्जयुगली सुराणामानन्दप्रबलनतया मण्डनतया नखेन्दुज्योत्स्नभिर्विश्रुमरतमः खण्डनतया वयोजश्रीद्वेषव्रतरततया क्वच्चरणयो विलासः कामाक्षी प्रकटयति नैषाकरदशाम् शितिम्ना कान्तीनां नखरजनुषां पादनिलिनच्छावीनां सोनिम्ना। तव जननि कामाक्षी नमने लभन्ते मन्दारग्रथितनवबन्धूककुसुमस्रजां सामीचीन्यं सुरपुरपुरन्ध्री कचभराः स्फुरन्मध्ये शुद्धेनकिरणदुग्धाब्धि पयसां वहन्नब्जं चक्रं धरमपि च लेखात्मकतया श्रितोमास्यं रूपं श्रियमपि दधानो निरुपमां त्रिधामा कामाक्षः मदनलिननामा विजयते नखश्रीसन्नद्धस्तवकनितः किरणैः विसङ्गैः कामाक्षी प्रकटतलसत्पल्लवरुचिः सतां गम्यः सकल सकलफलदाता सुरतरुः पादोऽयं तिहि न गुरिराजन्यतनये वषट् कल कर्मलहरि कर्मलहरिहविंशि प्रौद्दण्डं ज्वलति परमज्ञानदहने महीयान् कामाक्षि स्फुटमहसि जोहोतिसुधियां मनोवेद्यां मातस्तव चरणयज्वा गिरिसुते महामन्त्रन् किञ्चन्मणिकटकनादैर्मृदु जपन् क्षिपन् दिक्षु स्वच्छं न करुचिमयं भास्मनरजः नतानां कामाक्षी प्रकृतपटुरच्छाट्य ममता विसाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम् उदीते भोदेन्दौ तमसि नितरां जगुष्मिदशां दरिद्रां कामाक्षी प्रकटमनुरागं विदधति सितेनाच्छाद्याङ्गं न खरुचि पटेनां पुरन्ध्रीते मातः स्वयमभिसरत्येव हृदयम् दिनारम्भः सम्पन्नलिनविपिनानाम् अभिनवो विकासो वा सन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षी प्रकटपरमज्ञानशिशिनः चक्रास्ति तत्पादस्मरणमहिमा शैलतनये द्रुतच्छायां नित्यं सरसिरुहमैत्रीपरिचितं निधानं दीप्तीनां निखिलजगताम्भोधजनकम् मुमुक्षूणां मार्गप्रधनपटुकामाक्षी पदवीं पदन्ते पातङ्गीं परिकलयते पर्वतसुते शनैः स्थिर्वा मोहाम्बुधिमदसमारोढुमनसः क्रमात् कैवल्याख्यां सुकृतिसुलभां सौधवलभीं लभन्ते निःश्रेणिमिव झूटिति कामाक्षी चरणं पुरश्चर्याभिस्ते पुरमदनसीमन्तिनी जनः प्रचण्डार्ति क्षोभप्रमदनकृते प्रातिभसरितप्रवाहप्रोत्थण्डी करणजलदाय प्रणमतां प्रदीपाय प्रौढे भवतमसि कामाक्षी चरणप्रसादोन्मुक्षाय स्पृहयति जनोऽयम् जननि ते मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यं यान्ति परिणति दरिद्राणा सुषमा गुणोत्कर्षान्मञ्जीरकलकलैर्तर्चनपटुः प्रवालं कामाक्षः परिहसति पादाब्जयुगली जगद्रक्षा दक्षा जलजरुचिशिक्षा पटुतरा सम्नैर्नम्या रम्या सततमभिगम्या बुधजनैः द्वयी लीला तटी सीमा धामा तव जननिकामाक्षीपदयोः गिरां दूरौ चोरो जडिमतिमिराणाम् कृतजगत्परित्राणौ सोणौ मुनिहृदयलीलैकनिपुणौ नखैस्मेरौ सारौ निगमवचसां खण्डितभवग्रहोन्मादौ पादौ तव जननि कामाक्षी कलये अविश्रान्तं पङ्कं यदपि कलयन् यावकमयं निरस्यन् कामाक्षी प्रणमनजुषां पङ्कमखिलम् जुलाकोटिद्वन्द्वं धददपि च गच्छन्न तुलतां गिरामार्गं पादो गिरिवरसुते लङ्घयति ते प्रवालं स्रविलं विपिनविवरे वेपयति या सुरल्लीलं बालातपमधिकबालं वदति या रुचिं साञ्यां वन्द्यं विरचयति या वर्धयतु सा शिवं मे कामाक्षा वदलनिनपाटल्यलहरी किरं ज्योत्स्ना रितिं नखमुखरुचाहं समनसां वितन्वानः प्रीतम्बिकचतरुणाम्बोरुहरुचिः प्रकाशः श्रीपादस्तव जननि कामाक्षी तनुते शरत्कालप्रौढीं शशिसकलचूडप्रियतमे नखाङ्कुरस्मेरद्युतिविमलगङ्गाम्भसि सुखं कृतस्नानं ज्ञानामृतमलमासाद्य नियतम् उदञ्चन्मञ्जीरस्फुरणमणिदीपे मम मनो मनोज्ञे कामाक्षच्चरणमणिहर्म्ये विहरताम् भवाम्भोदौ नौकां जडिम विपिने अमर्त्येन्द्रादीनामधिमुकुटमुत्तं सकलिकां जगत्तापे ज्योत्स्नामकृतकवचः पञ्जरपुटे सुखस्त्रीं कामाक्षा मनसि कलये प्राकास्य परत्मा प्राकाश्यप्रतिफलनचुञ्चुः प्रणमतां मनोज्ञा त्वत्पादो मणिमुकुरमुद्रां कलयते मदीयां कामाक्षी प्रकृतिमसृणाः शोधकदशां विधातुं चेष्टन्ते बलरिपुवधूटीकचभराः अविश्रान्तं तिष्ठन्न कृतकवचः कन्दरपुटीकुटीरान्तः प्रौढं न करुचि सटालीं प्रकटयन् प्रचण्डं खण्डत्वं नयतु मम कामाक्षी तरसा तमो वेदण्डेन्द्रं तव चरणकण्टीरवपतिः पुरस्तात्कामाक्षी प्रचुररसमाखण्डलपुरी पुरन्ध्रीणां लास्यं तव ललितमालोक्यशनकैः नखश्रीभिः स्मेरा बहुवितनुते नूपूरवैः चमत्कृत्या शङ्के चरणयुगली चाटुरचनाः सरोजं निदन्ति नखकिरणकर्पूरशिशिरा निषिक्ता माररुर्मुकुटशिशिरे काहिमजलैः स्फुरन्ती कामाक्षी स्फुटरुचिमये पल्लवचये तवा दत्ते मैत्रीं पदकसुदृश पादयुगली नतानां सम्पत्तेरनवरतमाकर्षणजपः परोहन्त संसारप्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षी स्मरहरमनोमोहनजपः पटीयान्नः पायत्पदनलिनमञ्जीरनिनदः वितन्वीतानाथे मम शिरसि कामाक्षी कृपया म्भोजन्यासं पशुपरिभृडप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमपकम्पापरिसरं दृशानानन्दन्ते नलिनभवनारायणमुखा प्रणमोद्याद्बृन्दारमुकुटमन्दारकलिका विलोलल्लोलम्बप्रकरमयधूमप्रचुरिमा प्रदीप्तः पाटल्यलहरी।। कृशानुः कामाक्ष मम दहतु संसारविपिनम् वलक्षश्रीवृक्षाधिपसिषु सदृक्षैस्तवनखैः जिदृक्षुर्दक्षत्वं सरसिरुह भिक्षुत्वकरणे क्षणान्मे कामाक्षी क्षपितव संक्षोभगरिमा वैचो वैचक्षण्यं चक्षण्यं चरणयुगलीपक्ष्मलयतात् समन्तात् कामाक्षि क्षततिमिरसन्तानसुभगान् अनन्ताभिर्भाभिर्दिनमनुदिगन्ता निर्वचयन् अहन्ताया हन्ता मम जडिमदन्तावलहरिः विभिन्तां सन्तापं तव चरणचिन्तामणिरसौ ददानो नो भास्वत्तामम् अमृतनिलयो लुहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतो मन्दो गङ्गाधरमहिषी कामाक्षी भजतां नमःकेतुर्मातस्तव चरणपद्मो विजयते नयनतीं दासत्वम् नलिनभवमुख्यानसुलभप्रदानदीनानाम् अमरतरुदौर्भाग्यजननीं जगज्जन्मक्षेमक्षयविदुषु कामाक्षि पदयोद्धूरीणामिष्टे करस्तव भणितुमाहोपुरिशिखाम् जिनोयं सन्तप्तो जननि भवचण्डां सुकिरणैः अलब्धवैकं सीतं कणमणिपरज्ञानपयसः तमोमार्गे पान्दस्तव घटति कामाक्षि शिशिरां पदाम्भोजायां परमशिवजाये मृगयते जयत्यम्बा श्रीमन्नखकिरणचीनां सुखमयं वितानं बिभ्राणे सुरमुकुटसङ्घटमसृणे निजारुण्यक्षोमस्तरणवती कामाक्षी सुलभा बुधे संविन्नारि तव चरणमाणिक्यभवने प्रीतिमहाकामाक्षी स्फुरिततरुणादिच्यकिरणश्रियो मूलद्रव्यं तव चरणमन्द्रीन्द्रतनये सुरेन्द्रा समापूरयति यदसोध्वान्तमखिलं धुनिते दिग्भागनपि च महसा पाटलयते महाभाष्या व्याख्यापटुसेनमारोपयति वा स्मरव्यापारे राश्यापिशुननिटिलं कारयति वा द्विरेफाणामध्य सयति सततं वाधिवसतिं प्रणम्रान् कामाक्ष पदनलिनमहात्म्या गरिमा विवेकाम्बस्तोत्रस्वप्नपरिपाटी शिशिरिते समीभूते शस्त्रस्मरणहलसङ्कर्षणवशात् सतां चेतः क्षेत्रेव पति तव कामाक्षी चरणो महासम्बित्सस्यप्रकरवरबीजं गिरिसुते दधानो मन्दारस्तवकपरिपाटीं न खरु च वहं दीप्तां शोणाङ्गुलिपटलचाम्पेयकलिकाम् अशोकोल्लासं नः प्रचरयतु कामाक्षी चरणो विकासे वासन्तः समय इव ते सर्वदयते नखां सुप्राचुर्य प्रसुमरमरालालीधवळः पुरन्मञ्जीरोध्यन्मरकतमः शैवल्ययुतः भवत्याः कामाक्षी स्फुटचरणपाटल्यकपटो नदः सोणाभिक्षो नगपतितनूजे विजयते धुनानं पङ्कोघं परमसुलभं कण्टककुलैः विकासव्यासङ्गं विधदपपराधीनमनिशं नखेन्द्रज्योत्स्नभिर्विशदरुचिकामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम् करीन्द्राया दृह्यत् अलसगतिलीलासु विमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्बोज द्वन्दं तव तदपि कामाक्षीहृदयं मुनीनां शान्तानां कदमनि समस्मै स्पृहयते निरस्ता शोणिम्ना चरणकिरणां तव शिवे समिन्धाना सन्ध्यारुचिरचरराजन्यतनये असामध्यादेनं परिभवितुमेतस्समरुचाम् सरोजा जाने मुकुलयति शोभां प्रतिदिनम्